एकः सौभरिर्नामा पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले तारक्ष्यं साक्षदैक्षताग्रे कदाचित् त्वद्वाहन्तं सक्षुधं तृक्षसूनुं मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते सप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियः क्ष्वेलदर्पात् सर्पारातेः कल्पितं भागमस्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षाक्षिप्तस्तद्दुरापम्पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा वीक्षताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदा क्षीरपाणिं मुक्त्वा याते यामुनं काननान्तम् त्वय्युद्दामग्रीष्म भीष्मोष्मतप्ता गोपाला व्यापिबन् क्ष्वेलतोऽयं नश्यज्जीवान् विच्युताङ्क्ष्मातले तान् विश्वान् पश्यन् अच्युतत्वं दयार्द्रः प्राप्योपान्तं जीवयामासिद्धत्रा पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्थुथिता गोपसङ्घाः दृष्ट्वाग्रे त्वां तत्कृतं तद्विदन्तः स्वामालिङ्गन् दृष्टनानाप्रभावा गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षभाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिद् आनन्दमूर्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्दा इत्युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगां तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्माया वायुगेहाधिनाथ गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायणीयं 55వ దశకం अथवारिणि घोरतरं फणिनं प्रतिवारयितुं घृतधीर्भगवन् धृतमारिधत्तीरगणीपतरुं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुहुरेण च तं नवपल्लवतुल्यमनोज्ञरुचा रदवारिणि दूरतरं न्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजला परिमज्जयति स्म धनुःशतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परीक्षुभिता भ्रमितोदरवारिनिनादभरैः उदकादुदगादुरगाधिपति स्वदुपान्तमसान्तरुषान्धमनाः फणशृङ्गसहस्रविनिसृमराजलदा अग्निकणोग्रविशाम्बुदरं पुरतः फणिनं समलोकयथा बहुशृङ्गिणमञ्जनशैलमिव जलदक्षिपरीक्षरदुग्रविशः स्वसनोष्मभरः समहाभुजगः
परिदस्य भवन्तमनन्तबलं समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे प्रजगेहतलेऽप्यनिमित्तसतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशामवलोक्य जिहासुषु जीवभरं फणिबन्धनमासु विमुच्य जवादुदकं यतः सदृशा भवता अधिरुह्य ततः फणिराजफणान् ननु ते भवता मृदुपादरुचा कलसिञ्जित्तनूपुरमञ्जुमिलात् करकङ्कणसङ्कुलसङ्क्वणितं जहृषुः पशुपास्तुषुर्मुनयो वरुषुः कुसुमानि सुरेन्द्रगणाः त्वयि नुत्यतिमारुतगेहपते परिपाहि समां त्वमदान्तगदात्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायणीयं 56వ दशकं। रुचिरकम्पितकुण्डलमण्डलः सुचिरमीसरनत्तिथपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमथन् पङ्करुहाचिरं यहरधाः करतालमनोहरं त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसी फणिपताववसीदति सन्नता तदबलास्तव माधवपादयोः अयि पुरैव चिराय परिसृता त्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपथैः स्तवैः नुनूरीस भवन्तमयन्त्रितं फणिवधूजन भक्तिविलोकना प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युतजीविता स्वयि समर्पितमूर्तिरवानमात् रमणकं व्रजवारिधिमध्यगं फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यत्तिमानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रजा ज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगदाः स्वजनैर्दिवसावधौ निशि पुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्धसमन्ततः प्रभुदिता नथ पालय पालयेति उदयदार्तरवान् पशुपालकान् अवितुमासु पपाथ महानलं किमिह चित्रमयं खलु ते मुखं शिखिनिवर्णतयेव हि पीततापरिलसद्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैः विभो हर हरे दुरितैः सह मे गदान्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायणीयं 57వ दशकं। रामसखः क्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनुभिरपि गोपानां धेनुभिरपि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं बृन्दावनश्रियं विमलां काण्डीरैः सह बालैः बाण्डीरकमागतो वटं क्रीडन् तावत्तावकनिधनस्पृहयालु
गोपमूर्तिरदयाळुः दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यभिजानन्निव तेन समं निबद्धसौहार्दः पटनिकटे पट्टुपसुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्घं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतम् अन्वमन्यथा भगवन् कल्पितविजातृवहने समरे परयूथकं स्वदयिततरं श्रीदामानमधत्ता पराजितो भक्तदासतां प्रधयन् एवं बहुषु विभूमन् बालेषु वहस्सु वाह्यमानेषु रामविजितः प्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनी विहितगरिमभरे दैत्यः स्वरूपमागाद्यद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः स्त्वन्मुखमालोक्य दूरतो रामः विगतभयो धृतमुष्ट्या वृषदुष्टं सपति पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलम् आलिलिङ्गितः प्रेम्णा तावन्मिलतोः युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालं विहाय सद्यो लोलम्बरुचे हरेः क्लेशान् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायणीयं 58వ दशकम् त्वयि विहरणलोले बालजालैः प्रलम्बा प्रमदनसविलम्बे देनवः स्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनम् ऐशिकाख्यमीशां बभूवुः अनधिगतनिदाघा क्रौर्यबृन्दावनान्तात् बहिरिदमुपयाताः काननं देनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मतापा प्रसरविसरदम्भस्याकुलाः स्तम्भमापुः तदनु सहसहायैर्दूरमन्विष्य सौरे गलितसरणी मुञ्जारण्यसञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमानेतु मारा त्वयि गतवती हि सर्वतोऽग्निर्जजृम्भे सकलहरिति दीप्ते घोरभाङ्गारभीमे सिकिनि विहतमार्गा अर्धदग्धा इव ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं पृशमिति तव वाचा मीलिता क्लेषु तेषु क्वनु दवदहनोऽसौ कुत्र मुञ्जाटवीसा सपति ववृत्तिरेते हन्ता भाण्डीरदेशे जय जय तव माया केयं मीसेति तेषां नुतुभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरः पाटलादि प्रसवनिकरा मात्रग्राह्यघर्मानुभावे त्वयि विमुखमिवो उच्चैस्तापभारं वहन्तं तव भजन वदन्तः
पङ्कमुच्छोषयन्तं तव भुजवदुदं च भूरि तेजः प्रवाहं तपसमयमनैषीः व्यामुनेषु स्थलेषु तदनु जलदजालैः स्वद्वपुस्तुल्यभाभिर्विलसदमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्र शिखिकुलनवकेकाकाकुभिः स्तोत्रकारी स्फुटकुटजकदम्बस्तोमा पुष्पाञ्जलिं च प्रविदतदनुभेजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपुरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायणीयं 59 दशकम्। त्वद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरिचिन्मुदात्मकं वीक्ष्य सम्मुहुरन्वहं श्रियः मन्मथोन्मथितमानसाः क्रमात्तद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः तद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादपामास्थितः प्रत्यपूरयत वेणुनालिकां मारबाणधुतकेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दुषदामपि प्रभो तावकं यजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीदलं ताळसञ्चलितपादपल्लवं तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्क भवदङ्गदर्शिनीः केचरीः खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो भत कृतं दुराशयेति आकुला मुहुरिमाः समामुहन् प्रत्यहं च पुनरिद्ध मङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवसास्त्वयि प्रभो नित्यमापुर्ह्य कृत्य मूढताम् रागस्तावजायते हि स्वभावा नोक्ष्मोपायो यत्नतः स्यान्यवा स्यात् तासां त्वेकं त्वद्वयं लब्धमासी भाग्यं भाग्यं पाहि वातालये सा। गोपिका जीवनस्मरणं गोविन्द गोविन्द।